भविष्यपुराणम् उत्तरपर्व त्रयशीत्यधिकशततमोऽध्यायः। महाभूतघटदानविधिवर्णनम्। श्रीकृष्णोवाच अथ सम्प्रवक्ष्यामि दानमन्यत्तवोत्तमम्। महाभूतघटं नाम महापातकनाशनम्। पुण्यां तिथिं समासाद्य स्वनोलिप्ते गृहाङ्गणे कारयेत् काञ्चनं कुम्भं महारत्नान्वितं पुनः प्रादेशादङ्गुलशतं यावत् कुर्यात् प्रमाणतः शक्त्या पञ्चफलादूर्ध्वम् आशताच्च नरोत्तमा। क्षीराज्यपूरितं कृत्वा कल्पवृक्षसमन्वितम् पद्मासनगतास्तत्र ब्रह्मविष्णो महेश्वराः लोकपाला महेन्द्राश्च स्ववाहनसमास्थिताः। ऋग्वेदसाक्ष्यसूत्रश्च यजुर्वेदसपङ्कजः वीणाधारी सामवेदो ह्यथर्वा स्रक्चुभान्वितः पुराणवेदो वरदः साक्ष्यसूत्रकमण्डलुः। सप्तधान्यानि पुरतः स्थापयेच्छक्तितो बुधः पादुकोपाणः छत्रं चामराग्र्यासनायुधान्। एवं प्रकल्प्य विधिवन् महाभूतघटं नरः गुडसारोपरिगतं माल्यवस्त्रैरथार्चयेत्। अथ पर्वसमीपे तु स्नात्वा नियतमानसः त्रिप्रदक्षिणमावृत्य मन्त्रमेतमुदीरयेत्। यस्मान्न किञ्चिद् अप्यस्ति महाभूतैर्विना कृतम् महाभूतमयश्चायं तस्माच्चान्तिं ददातु मे। अत्र सन्निहिता देवाः स्थापिता विश्वकर्मणा ते मे शान्तिं प्रयच्छन्तु भक्तिभावेन पूजिताः। इत्येवं पूजयित्वा तु महाभूतघटं नरः ब्राह्मणं पूजयित्वा तु भूषणाच्चादनादिभिः महाभूतघटं दद्यात् पर्वकाले यथव्रतः। पुनः प्रदक्षिणीकृत्य ब्राह्मणं तं क्षमापयेत्। अनेन विधिना यश्च दानमेतत् प्रयच्छति 21 कुलोपेतः शिवलोके प्रयात्यसो। पुण्यक्षयादिहाभ्येत्य राजा भवति धार्मिकः अजेयशत्रुसङ्घातैर्महाबलपराक्रमः क्षत्रधर्मरतो विद्वान् देवब्राह्मणपूजकः। अष्टापदोत्तमघटं विमलं विधाय ब्रह्मेश केशवयुतं सह लोकपालैः क्षीराज्यपूर्णविवरं प्रणिपत्य भक्त्या विप्राय देहि तव दानशतैकिमन्यैः। विप्राय देहि तव दानशतैकिमन्यैः। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे महाभूतघटदानविधिवर्णनं नाम 83 उत्तरशततमोऽध्यायः।